श्री वेंकटेश स्तोत्रम हरि ओम। वेङ्कटेशो वासुदेवो प्रद्युम्ना भूतिविक्रमः सङ्कष्टो नरेन्द्रस्य शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपति कृष्णो केशवो गरुडध्वजा वराह वामनश्चैव नारायणाय धोक्षजः श्रीधरः पुण्डरीकाक्ष सर्वदेवस्तुतो हरिः नारसिंह महासिंह सूत्राकारा पुरातनः रमानाथो महिर्भर्ता मधुरः पुरुषोत्तमः चोलपुत्रप्रियश्चान्तो ब्रह्मादीनां वरप्रदः श्रीनिधि सर्वभूतानां भयकृतभयनाशनं श्रीरामो रामभद्रश्च भावबन्धैकमोचकः भूतावासो गिरिवासो श्रीनिवासाय श्रियपतिः अच्युत अनंत गोविंद विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदेवतं समस्तदेवैककवचं सर्वदेवशिखामणिः इति तं कितितं यस्य विष्णुरमति तेजसः त्रिकालये पठे नित्यं पापं तस्य न विद्यते राजे द्वारे पठेद्घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचनः अपुत्रो लभते पुत्रो निर्धनो धनवान् भवेत् रोगार्थो मुचते रोगोद्बन्धोर्मुचते बन्धनात् वद्यदिष्टं तमं लोके तत्तत् प्रोणोप्त्यसंशयः ऐश्वर्ये राजसन्मानं भक्तिमुक्तिफलप्रदम् विष्णुर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्व ऐश्वर्यरूणां सर्वमङ्गलकारकं मायावी परमानन्दं तत्त्वा वैकुण्ठ उत्तमं स्वामी पुष्करणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामिताताय प्रदायने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमो नमः। श्रीकृष्णार्पणमस्तु।